अस्मदाचार्यवर्यन्तां वन्दे गुरुपरम्परां योनित्यमच्युतमदाम्बुजैक्वर्गं जामो हृदयस्तुतितराणि नायमेने अस्मद्गुरोर्भगवतोत्सुदैकन्दो रामानुजस्य शरणं प्रपद्ये मातापितायोने स्तनया विभूति सर्वं विदेव नियमेन वदन्मजाना आद्यस्य न कुलपदे अकुलाविरामं श्रीमद्गुरुदेवं रणमां मूर्तिना भूतस्य महादात्वे वर्तमाद श्रीभक्तिदारकुलदेवं भक्तांगेन प्रकारेति इंद्रविश्रां श्रीमत्तरां कुसुमनिं प्रणतोऽस्मै नित्यं शुक्लाम्बरधरं विष्णुजतिवर्णं चतुर्भुजं ध्याये सर्वविघ्नोपशान्तये यस्य सर्वभक्ताद्या परिषद्या परस्ततो विश्वक्सेनं नमाश्रये तदेव रत्नं सुदिनं तदेव धाराबलो चन्द्रबलो तदेव अस्मै वदे घरेको स्मरामि योगीश्वर कृष्ण यत्र वा सोदनधरः श्री गोविंद गोविंद श्री महाविष्णु आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय परार्थे वेदवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिण दिग्भागे श्रीरङ्गस्य उत्तर प्रदेशे कृष्णा कावेर्योः मध्यप्रदेशे अस्मिन् भगवदालये समस्त ब्राह्मण गुरुचरण सन्निधौ अस्मिन् वर्तमानेन व्यावहारिक तान्त्रमानेन शुभवादी षष्ठी संवत्सराणां मध्ये स्वस्ति श्री क्रोधनाम संवत्सरे उत्तरायणे ग्रीष्मर्तौ ज्येष्ठमासे शुक्लपक्षे अद्य पौर्णम्यां शुभदिनो वासरः वासरस्तु भगवद्गीतायां शुभनक्षत्र शुभयोग शुभकरण एवं वर्षे जन्मदिष्ठायां स्यां शुभदिनो अस्य श्री भगवतो देवदेवोक्तमस्य श्रीमद्गणाण्डकोटि ब्रह्माण्डरायस्य आशिर्वादस्य चावदानस्तुनोपस्य श्री श्रीदेवी भूदेवी समेत श्री प्रसन्न वेंकटेश्वर स्वामिनः प्रीत्यर्थं पाञ्चान्निलय मुकुटात्मक वार्षिक ब्रह्मोत्सव कर्मणि अद्य पंचमदिवसे सायंकाले न्यूनातिरेक प्रायश्चित्तार्थं सर्व मंत्र तंत्र विधि विपर्यास न्यूनातिरेक प्रायश्चित्तार्थं संकल्पित द्वादशाराधनां च करिष्ये इति संकल्प्य सिद्धमानस्य एवं गोत्रोद्भवस्य सुजित అస్యజమానస్య ఏవం గోత్రోద్భవస్య భక్తులందరూ కూడా మీ గోత్రనామాన్ని మనసులో తలుచుకోండి. గౌరవల్లి గోత్రోద్భవస్య సుబ్బారావు నామధేయస్య ఈశ్వరమ్మ నామ్ని సుజిత్ నామధేయస్య
गंगम्मा नाम्नीं श्रेयांसनामधेयस्य शेषम्मा नाम्नीं सहकुटुम्बानां समान्तवानां बालवल्लिगोत्रोद्भवस्य हरिबाबुनामधेयस्य पद्मा नाम्नीं सहकुटुम्बानां नानोलगोत्रोद्भवस्य कृष्णारेड्डिनामधेयस्य जयम्मा नाम्नीं सहकुटुम्बानां जैनोलगोत्रोद्भवस्य चन्द्रवेङ्कटेश्वरनामधेयस्य राजेश्वरी नाम्नीं चित्तेलगोत्रोद्भवस्य मधुसूदनरेड्डिनामधेयस्य माधवी नाम्नीं सहकुटुम्बानां रामजगोत्रोद्भवस्य तिरुपालरेड्डिनामधेयस्य अनुसूया नाम्नीं श्रीहररेड्डिनामधेयस्य अच्युता नाम्नीं अनुषा नाम्नीं वेदांशी नाम्नीं శ్రీనాథరెడ్డినామధేయस्य సాకుటుంబానాం భక్తులందరూ కూడా మీ గోత్రనామం మనసులో తెలుసుకోండి. అందరూ కూడా పలకండి. అస్మాకం సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివృద్ధి అర్థం యథా సంకల్పిత श्री श्रीदेवी श्री भूदेवी समेत श्री प्रसन्न वेंकटेश्वर स्वामिनः प्रीत्यर्थं वादशाराधना महोत्सव आचार्य श्रीहस्तेन कारयिष्ये इति संकल्प्य श्री भगवदाग्नेय भगवत्कैंकर्य रूपं द्वादशाराधनांग प्रथमाराधनं करिष्ये इति संकल्प्य ओम श्री श्रीरविंद्य महाज्ञं गंगाय विग्रहनगराय वाद्यरविंद्य महवाद्य सरस्वत्यारण्य वेवेत्यरण्यमण नाणियापरणः राज्यगर्भवन्यं क्रमेण पूर्वतः ब्रह्मणानुमोद्यास्वर भवत्रया प्रदर्शये तस्मिन् विरजानसिद्ध्यात्वा अष्टाक्षरे तत्वारवा भवित्रया तो नमो नारायणाय नमः किंचित् किंचित् जलं निक्षिप्य शेषजलेन पूजा द्रव्यायात्मानं च प्रोक्षये पवित्रः पवित्रो वा सर्वास्तागतो विवा स्मरे पुण्डरीकाक्षं सवाज्ञाभ्यन्तरस्तुतिरेकाक्षमण्डरीकाक्षमण्डरीकाक्षाय नमः ध्यानो कल्याणात्मकगात्राय कामितार्थप्रदायिने श्रीलक्ष्मीवेङ्कटनाथाय श्रीनिवासाय मङ्गलो ध्यायामि ध्यानमर्पयामि आवाहयामि అందరూ పలకండి. ఓం కేశవాయ నమః ఫలం భవతు మే పుష్పైర్నమః ఆవాహిత శ్రీ స్వామినః ప్రీత్యర్థం ప్రణామాత్ స్వాగత प्रतिमा सन्निधि सन्निरोध काव्यमुद्रां प्रदर्शयज्ञासंतुल्य हृदयाय नमः कृते सहस्राय विष्णु कवचायोन्नेत्राभ्यां षडविधेस्तराय वडो किरीटाकुण्डलापण माला शङ्खा चक्र श्री वत्सकौस्तुभ पद्मागतामुद्रां प्रदर्शयेत् भगवान् वामूले गरुडमुद्रां प्रदर्शयेत् हस्ते हर्षितोर्पयामादयोः आद्यतोर्पयां केशुजागवनेतोर्पयां विचार्येण सुमयामि स्नानान्तर्शुद्धागवनेतोर्पयामि वस्त्रगन्धपुष्पधूपदीपैरभ्यर्चयेत् श्रीगन्धान् धारयामि हरिद्राचूर्णं समर्पयामि कुङ्कुमादिव्यपरिमलगन्धान् धारयामि आयने देवराजने दूर्वारोहं पुष्पणैः यथा श्रवणयामि ग्रस्यग्रहारिमे हरयणार्थं पुष्पान् समर्पयामि पुष्पैः सम्पूजयामि ॐ वेङ्कटेशाय नमः शेषाद्रिनिलयाय नमः विष्णुगोचराय नमः विष्णवे नमः सदञ्जनगिरीशाय नमः वृषाकृतेन मेरुपुत्रगिरीशाय मन्दरस्वामिनदीशे नमः कुमारागल्पसेव्याय नमः विजयाय नमः सुवर्तलासदन्यत्वा श्रीरामचवराय नमः रामाय नमः नानाविधपरिमलपुष्पान् समर्पयामि सुपरिमलधूपम् ॐ मूर्धानन्दवर्गमृभञ्जावे
पुनः प्राणानाय पूर्वोक्त संकल्प प्रकारेण श्री देवदेवस्य निर्गांड कोटि ब्रह्मांड नायकस्य श्री श्रीदेवी भूदेवी समेत श्री प्रसन्न वेंकटेश्वर स्वामिनः प्रीत्यर्थं द्वादशाराधनं का द्वितीयाराधनं च करिष्ये संकल्प्य प्रथमतः श्रीं श्रीयज्ञरपुण्यवाच्यन्यो गंगाजलक्रमणकाय वाच्यरपुण्यवाच्यवाच्यन्तस्याजम्या ग्रहणज्ञात्मन्यो अरुणाय प्राणियात्रे महाति प्राणिये वाच्ये ध्वरुण्यवाग्रमेण बलवन्तः ब्रह्मणिकुन्दोद्या तदेवत्रया प्रदर्शये प्रजातन्ध्यात्वाक्षदेवत्ववारहं क्रियात्मनमो नारायणाय किञ्चिज्जलने क्षुद्यासेजले पूजा क्रियाणि आत्माञ्च प्रोक्तेत् प्रदः ध्यानम् शान्ताकारं भुजगेनं वर्तनाहं सुरेशं विश्वाकारं गगनजलं मेघवर्णं नवाङ्गं गमगमनेयं योगहत्यागम्यं वन्दे स्नोभयामि भगवते ध्यानसमर्पयामि आवाहयामि आसनं समर्पयामि आवाहयत श्री स्वामिनः प्रीत्यर्थं प्रणामः स्वागता प्रतिमा सन्निधि चन्द्रोदागं किमुद्रां हृदयाय नमः स्वाहा टिकाय कवचाय नेत्राभ्यां हृदयस्तराय भणकिरीटाकुण्डलाभरण माला शङ्का चक्रा श्री वत्साकौस्तुभा पद्मागदा मुद्रां प्रदर्शयेत् भगवान् वाममूले रुडमुद्रां प्रदर्शयेत् हस्तवाक्यं पादे अवाक्यं के रुद्राजम्यां जाके स्नानः संचालनेन समर्पयामि वस्त्रगन्ध पुष्पधूपदीपैरभ्यर्चयेत् पुष्पैः सम्पूजयामि आयने देवराजने धूर्पारबन्धविष्णीयता सुमण्डलीकाय समुद्रस्य ग्रहालङ्करणार्थं पुष्पैः पूजयामि एवं केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय विष्णवे नमः सूदरानन्दकृष्णाय नमः वामनाय नमः श्रीधराय नमः श्रीकेशाय नमः दामोदराय नमः सुब्रह्मण्य धूपं मूर्धान्दिवो अर्धं पृथिव्यामि नैवेद्यं वस्त्रं अट्टं पट्टुकोंडि आरोग्यं मेल
पूर्वोक्त प्रकारेण श्री भगवदाज्ञया भगवत्यैङ्कर्य रूपं द्वादशाराधनाङ्ग तृतीयाराधना च करिष्येति संकल्प्य श्री श्रीगुरुमन्येनः चर्किं गंगा योगप्रकारे वाच्यरविनयनाय वाच्यं सरस्वत्या धर्म्या त्रयमाच्या धर्म्यं वर्णाय स्वाणीयात्मेनः इति स्नानियो शान्त्या हितगुरुमन्येनः क्रमेण भजनानं गावनादिकं दोध्याकरणं त्रयापदर्गे तर्मे प्रजाविन्द्यात्ताष्टाक्षर्य तत्तवारमाभिमन्त्रया ॐ नमो नारायणाय नमः इति किञ्चिचरणं शिव्याचरणे उदात्म्यानि आत्मानन्दप्रभुत्रपवित्रो रुवात्तगतव्य यस्मैकुण्डरेगा सुवाच्या भितरश्रीमण्डरेगा श्रीमण्डरेगा ध्यानं श्रीराघवं दशरथात्मजं प्रमेयं सीतापतिन्द्रमुकुलान्वयत्वदीपो आधारभावरविन्ददलायदाक्षो रामो निशाचरविनाशकरणमामि ध्यायामि ध्यानसमर्पयामि आवाहयामि समर्पयामि प्रणाम स्वागत प्रथमा भोगीकरणं प्रदर्शे हृदयाय नमः हृदये स्वादिकाय वेङ्कटगौदाय नेत्राभ्यां हृदयरत्नाय बलगिरीडाकुन्दलाभमाला शङ्काचक्र श्रीवत्सगोत्सवात्मा वेदामुद्रां प्रदर्शे भगवान् पादमूले हरणमुद्रां प्रदर्शे तस्मेवाक्यम्बालयोवाच्यमुखे दालम्योदार्गे स्नानस्रणात्रसिद्धातुण्य वस्त्रगन्धपुष्पधूपदीपैरभ्यर्चयेत् पुष्पैः पूजयामि ॐ रामाय नमः ॐ कामभद्राय नमः ॐ नाजिवलोचनाय नमः ॐ नपुङ्गवाय नमः ॐ नेत्रानन्दितामित्राय नमः वाली प्रमदनाय नमः शाश्वताय नमः श्री रामचंद्र स्वामिने नमो नमः नानाविधमनोलक्ष्मान् समर्पयामि समर्पणधूपं मूर्धानद्वारकं प्रसव्यामि स्वाहाय कनकं समराजातरञ्जना नमो नारायणाय नमः प्रथमतः ध्यानो सौदर्यजन्यज्ञानादिविचित्रस्कृत्यदामित्रमर्थे वाच्यावाच्यान्तकालक्षतजगदाङ्गार भूम्नास्वदाम्नादो कर्जो दोरकर्जो जौडरिमोहकण्ठैकल्यकल्य ज्वाला ज्वालजन्यमाना वितरतवप्रां वीक्षया वीक्षितानि सुदर्शनाय विद्महे महाज्वालाय धीमहि नमस्तकर्पदोदयात् श्री स्वर्ण प्रणाम स्वागत प्रथमा भोगी जन्म प्राप्तदर्शे ज्ञानप्रिय हृदयाय नमः स्वाहा शिखाजीवन कवचाय नेत्राभ्यां अप्सराय बडो गिरिडाकुण्डलाभ्रमाला शङ्खा चक्र श्रीवत्स
कौस्तुभापदाकदां प्रदर्शय जटमुद्रां प्रदर्शय तस्य वर्तिनो प्रयामदे भवतेनो प्रयामि मुखे सुधात्मयन्दो प्रयामुदाके समयामि वस्त्रगन्धपुष्पधूपदीपे अभ्यर्चय पुष्पैः पूजयामि अचक्राय नमः चक्राय नमः चक्राय नमः चक्राय नमः द्वारचक्राय नमः प्रतिपदश्रेणि भीजनाय नमः वर्णस्व भूषणाय मङ्गले श्री सुदर्शनाय नमः नानाविधपर्वणोत्तरपुष्पान् समर्पयामि समर्पणधूपं मूर्धाननिवारणं प्रसज्यामि इति संकल्प्य क्रमेण सहस्रदाः श्रवणादिवृन्द सर्वमित्रया प्रदर्शय तस्मिन् वर्जापतिं ध्याताष्टाक्षर्या उक्तवान् नमो नारायणाय नमः किञ्चित् किञ्चित् जलनिक्षिप्य प्रथमतः ध्यानम् अखिल भवन जन्मस्तेम भंगादिलीले विरद विरद बोधं राधरक्षे गदेक्षे सुदिन सिर विदीप्ते ब्रह्मणि श्रीनिवासे भवद मम परस्मिन् श्रीमुषे भक्तिरूपा यायामि ज्ञानं समर्पयामि आवाहयामि प्रणाम स्वागतं विद्वाभङ्गीकरणं दाम्रे हृदयाय नमः तले स्वादिका वेङ्कटगोजायो नेत्राभ्यां शास्त्राय विडकिरीटानि कलावण माला शंका चक्रा श्री वत्सवत्वात्मा ददामुद्रामृतले भगवान् पादमूले जडमुद्रामृतले तस्मै भाग्यपादे भवान्यमुखे सुदानमीयम् अवजारकेण श्रवणं ज्ञानानन्दरसुदानीं वस्त्रगन्धपुष्पधूपदीपे अभ्यर्चय पुष्पैः पूजयामि सुवज्ज्वलास्मृत्यस्तु दैनावच्य भराय नमः ॐ रामाय नमः सोमत्वनाभाय नमः सदाभाय सुदाय नमः त्यक्तवैकुण्ठलोकाय नमः गिरिकुञ्जविहाराय नमः चन्द्रगोत्रेन्द्रस्वामिने नमः सिद्धराजनेत्राभ्य विजयाय नमः सुप्रभधूपम् आरगिम्बेन ॐ महादेवाय प्रसव्यामि
यतो बलं जगन्नाथ श्रावये ओम ऋषदेव नक्षुषदेव वनषदेव वनहिषदेव सर्वदेवतो ये देवा देवानां यज्ञया यज्ञया नागं संवत्सरेण पुरुषागमादते अहदादो हविषो यज्ञे अस्मिन् स्वयं जहत्वं तथोगस्य ये देवा देवेश्वरदेवत्ववायनो ये ब्रह्मणः पुर एतारो अस्या येभ्यो दत्ते भवते धामकिञ्जनते दिवो न पृथिव्या अधिष्ठिषु प्राणदा अपानदां ज्ञानदाश्चिक्षुर्दावर्तोदावरिवोदाः अन्यन्ते अस्मद्गवन्तो हृदयः पावको अस्मभ्यगं दिवो भव अग्निस्तिक्तेन शोधिषायगं जद्विष्णं यत्रिणम् अग्निर्नो वनंसुदेरयम् सैनानीकेन सुविदत्रो अस्मे यष्टादेवाम् आदिदक्षस्वस्ति अदभ्यो गोपा अदनः परस्ताम्ने यद्यवधुतरेवत्तिति మా కాసేపు నిశ్శబ్దంగా ఉండండి ప్రాణానాయ ఓం భూః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ ఆవో జ్యోతిరసమృతం బ్రహ్మోర్భవస్వరం పూర్వోక్తస్నాద ప్రకారేణ శ్రీ భగవదాజ్ఞేయ భగవత్కైంకర్య రూపం ద్వాదశారాధనాంగా షష్ఠ్యారాధనంతి కరిష్యేతి సంకల్ప్యాన్ ధ్యానం ह्रीङ्काराधनगर्भिदानलसिकां दुग्धीं कलां बिभ्रते सौवर्णां भरधारिणीं वरसुधां दौदां वन्दे पुस्तकवागमङ्कुशधरां दृग्भोजनामुज्ज्वलां वाङ्गौरीं त्रिपुरां परात्परकलां श्रीचक्रसंधारिणीं हरिः ओम् ध्यान समर्पयामि आवाहयामि आसनं समर्पयामि प्रणाम स्वागत प्रणाम सन्निधि सन्निरोध सामग्रीवंतराम प्रदर्शयन् ज्ञानं क्रिया प्रदया जन्मः जलते स्वादिकाय विष्णुवदाय नेत्राभ्यां वरदो अस्तराय भटो किरीटाकुण्डलाम्न माला शंका चक्रा श्री वत्सगोत्सवावताराम प्रदर्शयते हर्यं वाय हवज्यं मुखे सिद्धाजनीयं वस्त्रगन्धपुष्पदुपदीपैरभ्यर्चये पुष्पैः सम्पूजयामि कृष्णाय नमः कमलनाथाय नमः वसुदेवाय नमः जनार्दनाय नमस्ते वासुदेवाय नमः नमः लीलामानोदविक्राम श्रीवत्सगोत्सवधराय यशोदात्सलेन्मलेन चतुर्भुजार्थ शंकरादिगदाधरङ्गायुधायुधाय नमः सुब्रह्मण्य धूपं मार्गमवेल मूर्धान्तिवारमभ्यामये स्वानमनाय
ब्रह्मोद्भवस्वरं पूर्वोक्तप्रकारेण श्रीभगवदाख्याय भगवद्गीतारूपं बालजायवाधनाङ्गा सप्तम आराधनस्य करिष्ये निरकल्प्या ध्यानो निरपमकलसिद्ध नित्यलक्ष्मे समेतो निधिनिगमवेद्यो निस्तुलो वेङ्कटेशः निजचरणसमत्या सत्तमत्तो करक्षे निवसतो करे मे साङ्कृवत्तिं वितन्वन्नायामि ध्यान समर्पयामि प्रणामा स्वागता प्रतिमा सन्निधि सन्निरोधा समग्रवद्रां प्रतले हृदयाय जन्मः हृदये स्वास्काय रुद्रभुजाय नेत्राभ्यां झड अस्तराज बडो किरीटा कुंडलावन माला शंका चक्र श्री वत्सला कुंतलावना गदामुद्रां प्रतले भगवान बाणमूले गरुडां प्रतले श्रीमते वाक्यमादे भवाच्य मुखे सुधानुनिया अवतारकेन स्नानांतर सुधानुनिं वस्त्रगंध पुष्पदुवनिमैर्भ्यर्चयेत् पुष्पैः सम्पूजयामि ॐ चक्राब्धिगदाशालङ्कारोदाय नमः देवकी नन्दनाय नमः श्रीशाय नमः नन्दगोपप्रियात्मजाय नमः यमुनावेगम्भारिणे महाबलभद्रप्रियाय नमः पुत्राञ्जनाय नमः सकलासुरवञ्जनाय नमः नञ्जनामृतवञ्जने नमः सच्चिदानन्दविग्रहाय नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः आरम्भः नानाविधोत्तरश्वासोद्भयामि
नेत्राभ्यामो षडति हस्त्राय षडति किरीटाकुण्डलावनमाला शङ्काचक्राश्री वत्साकोत्सवां प्रदर्शय भगवान् मानमूले धरणमुद्रां प्रदर्शय तस्य भाग्यमालय भवाज्यमुखाय सिद्धान्तमेवदार्कय स्नानत्रणान्तरसिद्धात्मयं वज्रगन्धपुष्पदोपदीपैरभ्यर्चय पुष्पैः पूजयामि ओम शिवालिन्द्रक्षेत्रे महावं दुर्योधनकुलान्तकान् दुराक्रोरवदान स्वरूपप्रदर्शकान् सत्यवादयान सत्यसङ्कल्पाय नमः सत्यनामाकान्येन समुद्रावरुदं भीष्मोक्तप्रदायकाधिवा जगद्गुरुवे महाजगन्नाथाय नमः नानाविधपुष्पान् समर्पयामि आर्यवैलं ओम मूर्धादिवादं प्रदयामि ओम वामनाय नमः पदं भवतु मे पुष्पैः नमः ततः वेदशास्त्राणां प्रबन्धादेवलं कृता स्वावये ओम कोद्ययन्ते दुरिकारणस्याहारे शिवेमता भाविना दुर्हणायोन आधन्ये नामप्सुवा भगवान वातमूले धरणमुद्राप्रदर्शे तवाय श्रीस्वामिहस्ते भाग्यमाने भवान्यमुखस्तात्मनीं वस्त्रगन्धपुष्पदोपदीपैरभ्यर्चय पुष्पैः पूजयामि ओम जगन्नाथाय नमः वेणुनाथविशारदाय नमः सभासमुद्रं गिरे नमः बाणासुरगणान्तकाय नमः महाबलिवरहासन्दकाय पार्थसार्थै नमः व्यक्ताय नमः गीतामृतमहोदय नमः మాట్లాడేవాళ్ళు మా దయచేసి దుర్యోధన కులాంతకాయ నమః సురాక్రోరవదాన స్వరూపదర్శకాయ సత్యవాదే నమః नानाविधोत्तरस्वाध्वत्मयामि मार्गमेलं दानवादं विद्यामहि स्वाहाय
भवतु मे पुष्पैर्नमः वेदान्तरागो प्रबन्धादितमप्रगतान् श्रावये ॐ सरस्वती प्रिये प्रिये सरस्वती सरस्वती प्रिये प्रेयसे प्रेयसे प्रिये सरस्वती सरस्वती प्रिये प्रेयसे प्रिये प्रेयसे प्रेयसे प्रिये प्रिये प्रेयसे महे महे प्रेयसे प्रिये प्रिये प्रेयसे महे प्रेयसे महे महे प्रेयसे प्रेयसे महे विश्वदे विश्वदे महे प्रेयसे प्रेयसे महे विश्वदे महे विश्वदे विश्वदे महे महे विश्वद्येना एतानि विश्वदे महे महे विश्वद्येतानि विश्वद्येतानि एतानि विश्वदे विश्वद्येतानि देव एतानि विश्वदे विश्वद्येतानि दे एतानि देव एतानि एतानि दे धिये धियेत एतानि एतानि दे धिये दे धिये धिये दे दे धिये नामानि नामानि धिये दे दे धिये नामानि अग्धिये नामानि नामानि धिये धिये नामानि सुकृतम् सुकृतं नामानि धिये धिये नामानि सुकृतम् सुकृतमिति सुकृतम् हरिः ओम प्राणानाय पूर्वोक्तं प्रकारेण श्री भगवदाज्ञया भगवद्गीताय रूपं बाधानादनान्द तदमाराधनस्य हरिश्चेन कल्या प्रमदः ध्यानम् ओम क्षेरोगन्धप्रदेशे अर्जुनवनविलसैकटे मोक्तिकानां मालाभक्तादनस्तस्फटिकमणि निभये मोक्तिकैर्मण्डिताङ्गः आनंदेन पुनया अरिगलिकदा शंकपालमुकुन्दः यायामि ध्यानसमर्पयामि आवाहयामि आसनसमर्पयामि प्रणामस्वागतम् रोडमुद्रां प्रदर्शे तस्मै अवाद्यसमर्पयामि पादयोः समर्पयामि समर्पयामि हस्तगन्ध पुष्पधूपदीपैरभ्यर्चये पुष्पैः पूजयामि नमस्करोमि देनुनाथ विशारदाय नमः प्रभातं त्वं महाभारान्तरकरान्तकाय नमः निष्ठप्रतिष्ठात्रे नमः परिव्रहान्तकां वार्तदाभये नमः अव्यक्ताय नमः गीतामृतमहोदये नमः कालीयमणिमाणिक्यरञ्जिता श्रीमदां भुजानन्दमोदरामितभोक्त्रे नमो नमः आरम्भं मूर्धानिवर्णं संज्ञा ऋषिकेशाय नमः परं भवतु मे पुष्पैर्नमः वेदशास्त्रागमप्रबन्धादे तदोपलब्धग्रन्थान् श्रावये ॐ रात्रिं यच्छदानदे पूरुद्रादेव्या अक्षवेः विश्वारिश्रयोदिता पूर्वप्रावत्य निवतो देव्यो बुद्धताः ज्योतिषां पाददे नमः निरस्वता नमस्कृतो नमो देव्या यदि अपे देहदोह सहसा ते नमः ॐ हरिः ॐ भूः पूर्वोक्तप्रकारेण श्री भगवदाज्ञया भगवत्पादधाराङ्ग एकादश आराधनं च करिष्येति सङ्कल्प्य प्रथमतः ध्यानम् वेदानां नामवेदोऽस्मि देवानामस्मि वा
समर्पयामि प्रणामा स्वागता प्रतिमा सन्निधि सन्निरोध समुख्यवत्ना प्रदर्शे हृदयाय नमः हृदये स्वास्काय नमः कवचाय नेत्राभ्यामो सुधो अन्तराय नमः ग्रीटाकुण्डलां माला शङ्करङ्गाश्री वत्सकोस्तव पद्मागदामुद्रां प्रदर्शयत् भगवान् कालमूले गणमुद्रां प्रदर्शयन् नमस्ते हवद्यं मुखे सुधायुनेन्दोर्पयामि समयामि श्रवणान्तरुद्धायुनेन्दोर्पयामि वस्त्रगन्धपुष्पधूपदीपैरभ्यन्ते पुष्पैः पूजयामि अभ्यगम्यामि स्मत्वं श्रीदेव नमः वेङ्कटाय नमः सरकाय नमः योगी भुजिताय नमः योगी प्रमुखानन्द दैत्यसंग प्रणाय नमः देवदीपवदनं चमुदिदान्विकाय नमः चेतप्रवदनं प्रकाशवराय नमः नानादगमनवत्र स्वागतोर्पयामि संपूजयामि वेंकटेशाय नमः शेषाद्रिनिलयाय नमः प्रकल्पगोचराय नमः विष्णवे नमः सदञ्जलगिरीशाय नमः द्राद्रवदये नमः मेरुपुत्र गिरीशाय नमः स्वामिनिधे नमः श्री श्रीनिवास परब्रह्मणे नमो नमः
ప్రియతా జ్ఞానదో జ్ఞానదాపి యదోక్తం నగరం మయా తత్సర్వం శ్రీనారాయణ నమస్తే యంతమాత్రాని పదమాదాక్షరాని నోడాన్యాని విజ్ఞాని క్షమస్వ వరుణోత్తమా ఓం సహస్రశీర్ష పురుషః సహస్రవాద ఓం విశ్వదో భక్తులందరూ ఉభయకర్తలందరూ కూడా ధ్వజస్తంభం దగ్గరికి రావాల్సిందిగా కోరుతున్నాం. భక్తులందరికీ విజ్ఞప్తి, ఇప్పటి వరకు స్వామివారికి బ్రహ్మోత్సవంలో ఎటువంటి చిన్న చిన్న లోపాలున్నా కూడా అవన్నీ దోషాల కింద మిగిలిపోకుండా స్వామివారికి 12 ఆరాధనలు పూర్తి చేసుకున్నాం. తదుపరి శ్రీ పుష్పయాగాన్ని కూడా పూర్తి చేసుకున్నాం. ఇప్పుడు ధ్వజ అవరోహణ కార్యక్రమం జరుగుతుంది కావున భక్తులందరూ కూడా ధ్వజస్తంభం దగ్గరికి రావాల్సిందిగా కోరుతున్నాం.